श्रीपतये नमः। परब्रह्मणे नमः। परमात्मने नमः। श्रीमते रामानुजाय नमः। श्रीजानकी वल्लभो विजयते वंशी विभूषितकरान्नवनीलदाभात् पीताम्बरादरुणबिम्बफलाधरोष्ठात् पूर्णेन्दुसुन्दरमुखादरविन्दनेत्रात् कृष्णात् परं किमपि तत्त्वमहं न जाने। श्रीमद्भागवत महापुराणाय नमो नमः। हरये नमः। प्रत्यक्ष हरये नमः। श्रीमद्भागवते माहात्म्ये अथ पंचमोऽध्यायः। सूत उवाच पितर्युर्परते तेन जननी ताडिषा भृशं कवित्तं तिष्ठति ब्रूहि हनिष्ये लत्तया न चेत्। इति तद्वाक्यसन्त्रासात् जनन्या पुत्रदुःखतः कूपे पातः कृतो रात्रौ तेन सा निधनं गता। गोकर्णस्तीर्थयात्रार्थं निर्गतो योगसंस्थितः न दुःखं न सुखं तस्य न वैरी नापि बान्धवः। धुन्धकारी गृहे तिष्ठत् पञ्चपण्यवधूव्रतः अत्युग्रकर्मकर्ता च तत्पोषणविमूढधिः। एकदा कुलटास्तास्तु भूषणान्यभिलिप्सवः तदर्थं निर्गतो गेहात् कामान्धो मृत्युमस्मरन्। यतस्ततश्च संहृत्य वित्तं वेश्म पुनर्गतः ताभ्यो यक्षत्सु वस्त्राणि भूषणानि कियन्ति च। बहुवित्तचयं दृष्ट्वा रात्रौ नार्यो व्यचारयन् चौर्यं करोत्यसौ नित्य मतो राजा गृहीष्यति। वित्तं हृत्वा पुनश्चैनं मारयिष्यति निश्चितम्। अतोऽर्थगुप्तये गूढम् अस्माभिः किं न हन्यते। निहत्यैनं गृहीत्वार्थं यास्यामो यत्र कुत्रचित्। इति ता निश्चयं कृत्वा सुप्तं संबध्य रश्मिभिः पाशं कण्ठे निधायास्य तन्मृत्युमुपचक्रमुः। त्वरितं नाममारासौ चिन्तायुक्तास्तदा भवन् तप्ताङ्गारसमूहाश्च तन्मुखे विचिक्षिपुः। अग्निज्वालातिदुःखेन व्याकुलो निधनं गतः तं देहं मुमुचुर्गते प्रायः साहसिकाः स्त्रियः। न ज्ञातं तद्रहस्यं तु केनाप्यिदं तथैव च लोकैः पृष्ट्वा वदन्ति स्म दूरं यातप्रियो हिनः। आगमिष्यति वर्षेऽस्मिन् वित्तलोभविकर्षितः स्त्रीणां नैव तु विश्वासं दुष्टानां कारयेद्बुधः। विश्वासे यः स्थितो मूढः स दुःखैः परिभूयते। सुधामयं पचो यासां कामिनां रसवर्धनं हृदयं क्षुरधाराभं प्रियः को नामयोषितां। संहृत्य वित्तं तायाताः कुलटा बहुभर्तृकाः
धुन्धकारी बभूवाथ महान् प्रेतकुकर्मतः वात्यारूपधरो नित्यं धावन् दशदिशोत्तरं शीतात् परिक्लिष्टो निराहारपिपासितः न लेभे शरणं क्वापि हा दैवेति मुहुर्वदन् कियत्कालेन गोकर्णो मृतं लोकादबुध्यत अनाथं तं विदित्वैव गया श्राद्धमचीकरत् यस्मिन् तीर्थे तु संयाति तत्र श्राद्धम् अवर्तयत् एवं भ्रमन् स गोकर्णः स्वपुरं समुपेयिवान् रात्रौ गृहाङ्गणे स्वप्तु मागतो लक्षितः परैः तत्र सुप्तं च विज्ञाय धुन्धकारी स्वबान्धवं निशीथे दर्शयामास महारौद्रतरं वपुः सकृन्मेषः सकृद्हस्ती सकृन्महिषोऽभवत् सकृदिन्द्रः सकृश्चाग्निः पुनश्च पुरुषोऽभवत् वैपरीत्यमिदं दृष्ट्वा गोकर्णौ धैर्यसंयुतः अयं दुर्गतिकः कोऽपि निश्चित्यार्थतमब्रवीत् गोकर्ण उवाच कस्त्वमुग्रतरो रात्रौ कुतो यातो दशामिमां किमु वा प्रेतः पिशाचो वा राक्षसोऽसीति शंसनः सूत उवाच एवं पृष्टस्तदा तेन रोदोच्चै पुनः पुनः अशक्तो वनचोच्चारे संज्ञामात्रं चकारः ततोऽञ्जलौ जलं कृत्वा गोकर्णस्तमुदैरयत् ततसेकहत पापोऽसौ प्रवक्तुमुपचक्रमे प्रेत उवाच अहं भ्राता त्वदीयोऽस्मि धुन्धकारीति नामतः स्वकीयेनैव दोषेण ब्रह्मत्वं नाशितं मया कर्मणो नास्ति संख्या मे महाज्ञाने विवर्तिनः लोकानां हिंसकस्सोऽहं स्त्रीभिः दुःखेन मारितः अतः प्रेतत्वमापन्नो दुर्दशां च वहाम्यहं वाताहारेण जीवामि दैवाधीनफलोदयात् अहो बन्धो कृपासिन्धो भ्रातर्मामाशु मोचय गोकर्णो वचनं श्रुत्वा तस्मै वाक्यमथाब्रवीत् गोकर्ण उवाच त्वदर्थं तु गया पिण्डो मया दत्तो विधानतः तत्कथं नैव मुक्तोऽसि ममाश्चर्यमिदं महत् गया श्राद्धान्नमुक्तिश्चेत् उपायो नापरस्त्विह किं विधेयं मया प्रेत तत्त्वं वद सविस्तरं प्रेत उवाच गया श्राद्धशतेनापि मुक्तिर्मे न भविष्यति उपायं परं किञ्चित् त्वं विचारय साम्प्रतम् इति तद्वाक्यमाकर्ण्य गोकर्णो विस्मयं गतः शतशाद्रैर्न मुक्तिश्चेत् साध्यं मोचनं तव इदानीं तु निजं स्थानं मा तिष्ठ प्रेतनिर्भयः तन्मुक्तिसाधकं किञ्चित् दाचरिष्ये विचार्य च धुन्धकारी निजस्थानं तेनादिष्टगतो ततो गतः गोकर्णश्चिन्तयामास तां रात्रिं ततत्यगात् प्रातस्तमागतं दृष्ट्वा लोका प्रत्याशमागताः तत्सर्वं कथितं तेन यज्जातं च यथा निशि विद्वांसो योगनिष्ठाश्च ज्ञानिनो ब्रह्मवादिनः तन्मुक्तिं नैव ते पश्यन्तः शास्त्रसञ्चयान्
ततः सर्वैः सूर्यवाक्यं तन्मुक्तौ स्थापितं परं गोकर्णस्तम्भनं चक्रे सूर्यवेगस्य वै तदा। तुभ्यं नमो जगत्साक्षिन् ब्रूहि मे मुक्तिहेतुकम्। तत्श्रुत्वा दूरतः सूर्यं स्फुटमित्यभ्यभाषत। श्रीमद्भागवतान्मुक्तिः सप्ताहं वाचनं कुरु इति सूर्यवचः सर्वैः धर्मरूपं तु विश्रुतं। सर्वे ब्रुवन् प्रयत्नेन कर्तव्यं शूकरं त्विदं। गोकर्णं निश्चयं कृत्वा वाचनार्थं प्रवर्तितः। तत्र संश्रवणार्थाय देशग्रामजनाययोः पङ्क्वन्धवृद्धमन्दास्य तेऽपि पापक्षयाय वै। समाजस्तु महान् जातो देवविस्मयकारकः। सदैवासनमास्थाय गोकर्णो कथयत् कथां। सप्रेतोऽपि तदा यातः स्थानं पश्यन्नितस्ततः। सप्तग्रन्थियुतस्तत्रात् पश्य कीचकमुश्रितं। तन्मूलच्छिद्रमाविश्य श्रवणार्थं स्थितो ह्यसौ। वातरूपी स्थितिं कर्तुम् अशक्तो वंशमाविशत्। वैष्णवं ब्राह्मणं मुख्यं श्रोतारं परिकल्प्य स। प्रथमस्कन्धतः स्पष्टं माख्यानं धेनुजोऽकरोत्। दिनान्ते रक्षिता गाथा तदा चित्रं बभूवः। वंशैकग्रन्थिभेदोद्भूत सशब्दं पश्यतां सतां। द्वितीयनी तथा सायं द्वितीयग्रन्थिभेदनं। तृतीयनी यथा सायं तृतीयग्रन्थिभेदनम्। एवं सप्तदिनेश्चैव सप्तग्रन्थिविभेदनं कृत्वा सद्वादशस्कन्धः श्रवणात् प्रेतताञ्जहौ। दिव्यरूपधरो जातः तुलसीताममण्डितः। पीतवासा घनश्यामो मुकुटिकुण्डलान्वितः। ननाम भ्रातरं सद्यो गोकर्णमिति चाब्रवीत्। त्वयाहं माचितो बन्धो कृपया प्रेतकश्मलात्। धन्या भागवती वार्ता प्रेतपीडाविनाशिनी। सप्ताहोऽपि तथा धन्यः कृष्णलोकफलप्रदः। कम्पन्ते सर्वपापानि सप्ताहश्रवणे स्थिते। अस्माकं प्रलयं सद्यः कथा चेयं करिष्यति। आर्धशुष्कं लघुस्थूलं वाङ्मनस्कर्मभिकृतं। श्रवणं विदहेत् पापं पावकस्समिधो यथा। अस्मिन् वै भारते वर्षे सूर्यभिर्देव संसिदि। अकथा श्राविणां पुष्पां निष्फलं जन्म कीर्तितं। किं मोहतो रक्षितेन सुपुष्टेन बलीयसा। अध्रुवेण शरीरेण सुखजादृगतां विना। अस्ति स्तम्भं स्नायुबद्धं मांसशोणितलेपितं। चर्मावनद्धं दुर्गन्धं पात्रं मूत्रपुरुषयोः। जराशोकविपाकार्थं रोकमन्दिरमातुरं। दुष्पूरं दुर्धरं दुष्टं सदोषं क्षणभङ्गुरं। कृमिविध्वंससंज्ञान्तं शरीरमिति वर्णितम्। अस्थिरेण स्थिरं कर्म कुतोऽयं साधयन्नहि। यत्प्रातः संस्कृतं चान्नं सायं तच्च विनश्यति। तदीयरहसं पृष्ठे कायिका नाम नित्यता। सप्ताश्रवणालोके प्राप्यते निकटे हरि।
अतिदोषनिवृत्त्यर्थम् एतदेव हि साधनम्। बद्बदा इव तोयेषु मशका इव जन्तुषु जायन्ते मरणायैव कथाश्रवणवर्जिताः। जडस्य शुष्कवंशस्य यत्र ग्रन्थिविभेदनं चित्रं किमु तदा चित्तग्रन्थिभेदकथाश्रवात्। भिद्यते हृदयस्ग्रन्थि छिद्यन्ते सर्वसंशयाः। क्षीयन्ते चास्य कर्माणि शब्दाः श्रवणे कृते। संसारकर्दमालेप प्रक्षालनपटीयसि कथातीर्थे स्थिते चित्ते मुक्तिरेव बुधैः स्मृताः। एवं ब्रुवति वै तस्मिन् विमानमागमदत्तदा वैकुण्ठवासिभिर्युक्तं प्रस्फुरत्युक्तिमण्डलं। सर्वेषां पश्यतां भेजे विमानं धुन्धुलिषुतः। विमाने वैष्णवान् वीक्ष गोकर्णो वाक्यमब्रवीत्। गोकर्णोवाच अत्रैव बहवः सन्ति श्रोतारो मम निर्मलाः। आनीतानि विमानानि न तेषां युगपत् कुतः। श्रवणं समभागेन सर्वेषामिह दृश्यते। फलभेदः कुतः जातः पब्रुवन्ति हरिप्रियाः। हरिदासा ऊचुः श्रवणस्य विभेदेन फलभेदोऽत्र संस्थितः। श्रवणं तु कृतं सर्वैः न तथा मननं कृतं। फलभेदस्ततो जातो भजनादपि मानद। सप्तरात्रमुपोष्यैव प्रेतेन श्रवणं कृतं। मननादि तथा तेन स्थिरचित्ते कृतं भृशम्। अदृढं च हतं ज्ञानं प्रमादेन हतं श्रुतं। संदिग्धो ह्यतो मन्त्रो व्यग्रचित्तो हतो जपः। अवैष्णवो हतो देशो हतं श्राद्धम् अपात्रकम्। हतमश्रो श्रोत्रिये दानम् अनाचारं हतं कुलं। विश्वासो गुरुवाक्येषु स्वस्मिन् दीनत्वभावना। मनोदोषजैश्चैव कथायां निश्चला मतिः। एवमादिकृतं चोत्स्यात् तदा वै श्रवणे फलं। पुनः श्रवान्ते सर्वेषां वैकुण्ठे वसति ध्रुवं। गोकर्णं तव गोविन्दो गोलोकं दासति स्वयम्। एवमुक्ताययुः सर्वे वैकुण्ठं हरिकीर्तनाः। श्रावणे मासि गोकर्णः कथामूचे तथा पुनः। सप्तरात्रिवतीं भूयः श्रवणं तैः कृतः पुनः। कथा समाप्तो यज्जातं श्रूयतां तच्च नारद। विमाने सह भक्तिश्च हरिराविर्बभूवः। जय शब्दा नमः शब्दास्तत्रासन् बहवस्तदा। पाञ्चजन्यध्वनिं चक्रे हरसा तत्र स्वयं हरिः। गोकर्णं दोषमालिङ्ग्यात् करोस्वसदृशं हरिः। श्रोतृनन्यान् घनश्यामान् पीतकौशेयवाससः। किरीटिनः कुण्डलनस्तदा चक्रे हरिक्षणात्। तदग्रामे स्थिता जीवा आश्वचाण्डालजातयः। विमाने स्थापितास्तेऽपि गोकर्णकृपया गता। गोकर्णकृपया तदा प्रेषिता हरिलोके च यत्र गच्छन्ति योगिनः। गोकर्णेन स गोपालो गोलोकं गोपवल्लभं। कथाश्रवणतः प्रीतौ निरेयो भक्तवत्सलः। अयोध्यावासिनः पूर्वं यथा रामेण सङ्गता तथा कृष्णेन नीता। गोलोकं योगिदुर्लभं यत्र सूर्यस्य सोमस्य सिद्धानां न गतिः तत्कदा। तं लोकं हि गतास्ते तु श्रीमद्भागवतश्रवात्। ब्रूमोऽत्र ते किं फलवृन्दमुज्ज्वलं
सप्ताहयज्ञेन कथासु सञ्चितं कर्णेन गोकर्णकथाक्षरो यैः पीतश्च ते गर्भगतानुभूयः वाताम्बपर्णाशनदेहशोषणैः तपोभिरुग्रैः चिरकालसञ्चितैः योगैश्च संयान्ति न तां गतिं वै सप्ताहगाथाश्रवणेन यान्ति माम् इतिहासमिमं पुण्यं शाण्डिल्योऽपि मुनीश्वरः पठते चित्रकूटस्थो ब्रह्मानन्दपरिप्लुतः आख्यानमेतत्परमं पवित्रं श्रुतं सकृद्वै विदहेत घौघं श्राद्धे प्रयुक्तं पितृतृप्तिमावहे नित्यं सुपाठादनुपुनर्भवं च। श्रीपद्मपुराणे उत्तरखण्डे श्रीमद्भागवत महात्म्ये गोकर्णमोक्षवर्णनं नाम पञ्चमोत्सवः। श्रीकृष्णार्पणमस्तु। अथ षष्ठोऽध्यायः। कुमारावुचुः अथ ते सम्प्रवक्ष्यामः सप्ताहश्रवणे विधिं सहासैर्वसुभिश्चैव प्रायः साध्यो विधिस्मृतः दैवज्ञं तु समाहूय मुहूर्तं प्रक्षयत्नतः विवाहे यादृशं वित्तं तादृशं परिकल्पयेत् नभस्य आश्विनोर्जा च मार्गशीर्षशुचिर्नभाः एते मासा कथारम्भे श्रोतॄणां मोक्षसूचकाः मासानां विप्रहेयानि तानि त्याज्यानि सर्वथा सहायाश्चेरते तत्र कर्तव्यासोद्यमाश्च ये देशे देशे तथा सेयं वार्ता प्रेष्या प्रयत्नतः भविष्यति कथा चात्र आगन्तव्यं कुटुम्बिभिः दूरे हरिकथा केचित् दूरे चाच्युतकीर्तनाः स्त्रिया शूद्रादयो ये च तेषां बोधो यतो भवेत् देशे देशे विरक्ता ये वैष्णवा कीर्तनोत्सुकाः तेष्वेव पत्रं प्रेष्यं च तल्लेखनमितीरितं सतां समाजो भविता सप्तरात्रं सुदुर्लभः अपूर्वरसरूपैव कथा चात्र भविष्यति श्रीभागवतपेयुषपानाय रसलम्पटाः भवन्तस्य तथा शीघ्रम् आयातप्रेमतत्पराः नावकाशः कदाचिच्चेत् दीनमात्रं तथापि तु सर्वथा गमनं कार्यं क्षणोत्रैव सदुर्लभः एवमाकारणं तेषां कर्तव्यं विनयेन च आगन्तुकानां सर्वेषां वासस्थानानि कल्पयेत् तीर्थे वापि वने वापि गृहे वा श्रवणं मतं विशाला वसुधा यत्र कर्तव्यं तत्कथास्थलं शोधनं मार्जनं भूमेर्लेपनं धातुमण्डनं गृहोपस्करमुद्धृत्य गृहकोणे निवेशयेत् अर्वाक्यपञ्चाहतो यत्नात् दास्तीर्णानि प्रमेलयेत् कर्तव्यो मण्डपप्रोक्षैः कदलीखण्डमण्डितः फलपुष्पदलैः विश्वक्वितानेन विराजितः चतुर्दिक्षु ध्वजारोपो बहुसम्पद्विराजितः ऊर्ध्वं सप्तैव लोकाश्च कल्पनीया सविस्तरं तेषु विप्रा विरक्ताश्च स्थापनीयाः प्रबुध्य च पूर्वं ते समासनानि कर्तव्यानि यथोत्तरं वक्तुश्चापि तदा दिव्यम् आसनं परिकल्पयेत् उदङ्मुखो भवेद् वक्ता श्रोता वा प्राङ्मुखस्तदा प्राङ्मुखश्चेद् भवेद् वक्ता श्रोता चोदङ्मुखस्तदा अथवा पूर्वदिग्गेया पूज्यपूजकमध्यतः
श्रोत्रेणामागमे प्रोक्ता देशकालादिकोविदैः विरक्तो वैष्णवो विप्रो वेदशास्त्रविशुद्धिकृत दृष्टान्तकुशलो धीरो भक्ता कार्योति निःस्पृहः अनेकधर्मविभ्रान्ताः स्त्रैणाः पाखण्डवादिनः शुकशास्त्रकथोच्चारैः त्याज्यास्ते यत् पण्डिताः भक्तुः पार्श्वे सहायार्थम् अन्यस्थाप्यस्तथाविधः पण्डितः संशयक्षेत्ता लोकबोधनतत्परः वक्त्राक्षौरं प्रकर्तव्यं दिनादवदर्वाप्रताप्तये अरुणोदये सो निर्वृत्य शौचं स्नानसमाचरेत् नित्यं संक्षेपतः कृत्वा सन्ध्याद्यं स्वप्रयत्नतः कथा विघ्नविघाताय गणनाथं प्रपूजयेत् पितॄन् सप्तशुद्ध्यर्थं प्रायश्चित्तं समाचरेत् मण्डलं च प्रकर्तव्यं तत्स्थाप्य हरिस्तथा कृष्णमध्यस्य मन्त्रेण चरेत् पूजाविधिक्रमात् प्रदक्षिणनमस्कारान् पूजान्ते स्तुतिमाचरेत् संसारसागरे मग्नं दीनं मा करुणानिधे कर्ममोहगृहीताङ्गं मा बुद्धर्भवार्णवात् श्रीमद्भागवतस्यापि ततः पूजाप्रयत्नतः कर्तव्या विधिना प्रीत्या धूपदीपसमन्विता ततस्तु श्रीफलं धृत्वा नमस्कारं समाचरेत् स्तुतिः प्रसन्नचित्तेन कर्तव्या केवलं तदा श्रीमद्भागवताख्योऽयं प्रत्यक्षः कृष्ण एव हि स्वीकृतोऽसि मया नाथ मुक्त्यर्थं भवसागरे मनोरथो मदीयोऽयं सफलः सर्वथा त्वया निर्विघ्नेनैव कर्तव्यो दासोऽहं तव केशव एवं दीनवचः प्रोच्य भक्तारं चाथ पूजयेत् शम्भोश्च वस्त्रभूषाभिः पूजान्ते तं च संस्तवेत् शुकरूपप्रबोधज्ञः सर्वशास्त्रविशारद एतत्कथाप्रकाशेन मदज्ञानं विनाशय तदग्रे नियमः पश्चात् कर्तव्यस्य यसे मुदा सप्तरात्रं यथाशक्त्या धारणीयस्य एव हि वर्णं पञ्चविप्राणां कथाभङ्गनिवृत्तये कर्तव्यं तैर्हरिर्जाप्यं द्वादशाक्षरविद्यया ब्राह्मणान् वैष्णवांश्चान्यान् तथा कीर्तनकारिणः नत्वा सम्पूज्य दत्ताख्यः स्वयमासनमाविशेत् लोकवित्तधनागार पुत्रचिन्तां विदस्य च कदाचित्तशुद्धमतिः स लभेत् फलमुत्तमम् आसूर्योदयमारभ्य सार्धत्रिप्रहरान्तकं वाचनीया कथा सम्यक् धीरः कण्ठस्वधीमता कथाविरामः कर्तव्यो मध्याह्ने घटिकाद्वयं तत्कथामनुकार्यं वै कीर्तनं वैष्णवैस्तदा मलमूत्रजयार्थं हि लघ्वाहारं सुखावहः हविष्यान्नेन कर्तव्यो एकवारं कथार्थिना उपोषसप्तरात्रं वै शक्तिश्चे शृणुयात् तदा घृतपानं पयःपानं कृत्वा वै शृणुयात् सुखं फलाहारेण वा भाव्यम् एकभुक्तं भुक्तेन वा पुनः सुखसाध्यं भवेद्यस्तु कर्तव्यं श्रवणाय तत् भोजनं तु वरं मन्ये कथाश्रवणकारकं नोपवासो वरः प्रोक्तः कथा विघ्नकरो यदि सप्ताहवर्तिनां पुंसां नियमाश्रुनारद विष्णुदीक्षाविहीनानां नादिकारकथाश्रवे ब्रह्मचर्यमदशुप्तिः पत्रावल्यां च भोजनं कथासमाप्तभुक्तिं च कुर्यान्नित्यं कथाव्रती द्विदलं मधुचैतैलं च वरिष्ठान्नं तथैव च भावदुष्टं पर्युषितं जह्यान्नित्यं कथाव्रती कामक्रोधं मदं मानं मत्सरं लोभमेव च दम्भं मोहं तथा द्वेषं दूरैश्च कथाव्रती वेदवैष्णवविप्राणां
गुरुगोव्रतीनां तथा तदा स्त्रीराजमहतां निन्दां वर्जयित्य कथाव्रती रजस्वलान्यं निजमलेक्ष पतितप्रात्यकैस्तदा द्विजदृढवेदबाह्यैश्च न वदेत्य कथाव्रती सत्यं शौचं दयादानं सत्यं शौचं दयामौनम् आर्जवं विनयं तथा उदारमानसं तद्वद् देवं कुर्या कथाव्रती दरिद्रश्च क्षयीरोगी निर्भाग्यः पापकर्मवान् अनपत्यो मोक्षकामः शृणुयाच्च कथामिमाम् अपुष्पाकाकबन्ध्या च बन्ध्याया च मृतार्भका स्रवत्कर्भा च या नारी तया श्राव्या प्रयत्नतः एतेषु विधिना श्रावे ततक्षयतरं भवेत् अत्युत्तमा कथा दुष्टा कोटियज्ञफलप्रदा एवं कृत्वा व्रतविधिमुद्यापनमथाचरेत् जन्माष्टमी व्रतमिवं कर्तव्यं फलकाङ्क्षिभिः अकिञ्चनेषु भक्तेषु प्रायो नोद्यापनगृहः श्रवणेनैव पूतास्ते निष्कामा वैष्णवा यतः एवं नगाः यज्ञेऽस्मिन् सप्ताहे श्रोतृभिस्तदा पुस्तकश्च भक्तुश्च पूजां कारयाति भक्तितः प्रसाद तुलसीमाला श्रोतृभ्याश्चाथ दीयतां मृदङ्गताललितं कर्तव्यं कीर्तनं ततः जयशब्दं नमः शब्दं शङ्खशब्दं चकारयेत् विप्रेभ्यो याचकेभ्यश्च वित्तं मन्नं च दीयतां विरक्तश्चेद् भवेत् श्रोता गीता वाच्या परेहनि गृहस्थश्चेतदा होमः कर्तव्यः कर्मशान्तये प्रतिश्लोकं जुहुयात् विधिना दशमस्य च पायसं मधुसर्पिश्च तिलान्नादिकसंयुतम् अथवा हवनं कुर्यात् गायत्र्या सुसमाहितः त्वयमयत्वा पुराणस्य परमस्य तत्त्वतः होमाशक्तौ वधौ हौम्यं तत्फलसिद्धये नानाच्छिद्रनिरोधार्थं न्यूनताधिकतानयोः दोषयो प्रशमार्थं च पठन्नाम सहस्रकं तेन स्यात् सबलं सर्वं नास्त्यस्मादधिकं यतः द्वादशब्राह्मणान् पश्चात् भोजयेत् मधुपायसैः दद्यात् सुवर्णं धेनुं च व्रतपूर्णत्वहेतवे शक्तौ फलत्रयमितं स्वर्णसिंहं विधाय च तत्रास्य पुस्तकं स्थाप्यं लिखितं ललिताक्षरं सम्पूज्यावाहनेन वाहनाद्यैः तदुपचारैः सदक्षिणं वस्त्रभूषणगन्धाढ्यैः पूजिताय तात्मने आचार्याय सुधीर्दत्त्वा मुक्त्वा स्याद्भवबन्धनैः एवं कृते विधाने च सर्वपापनिवारणे फलस्फलदं स्यात् पुराणं तु श्रीमद्भागवतं शुभं धर्मकामार्थमोक्षाणां साधनं स्यान्न संशयः कुमाराऊचुः इति ते कथितं सर्वं किं भूयः श्रोतुमिच्छसि श्रीमद्भागवतेनैव भुक्तिमुक्तिकरे स्थिते सूत उवाच इत्युक्त्वा ते महात्मानः प्रचुरभागवतीं कथां सर्वपापहरां पुण्यां मुक्तिप्रदायिनीं शृण्वतां सर्वभूतानां सप्ताहं नियतात्मनां यथाविधि ततो देवं तुष्टुः पुरुषोत्तमं तदन्ते ज्ञानवैराग्यं भक्तीनां पुष्टता परा तारुण्यं परमं च अभूत् सर्वभूतमनोहरं नारदस्य कृतार्थोऽभूत् सिद्धे स्वीये मनोरथे पुलकीकृतसर्वाङ्गः परमानन्दसंवृतः एवं कथा समाकर्ण्य नारदो भगवत्प्रियः प्रेमगदगदया वाचा तानुवाच कृताञ्जलिः नारद उवाच धन्योऽस्मन्नुग्रतोऽस्मि भवद्भिः करुणापरैः अद्य मे भगवान् लब्धः सर्वपापहरो हरिः श्रवणं सर्वधर्मेभ्यो वरं मन्ये तपोधनाः वैकुण्ठस्थो यतः कृष्णः
श्रवणाद्यस्य लभ्यते। सूत उवाच एवं ब्रोति वै तत्र नारदे वैष्णवोत्तमे। परिभ्रमन् समायातः शुको योगेश्वरस्तदा। तत्राययौ षोडशवार्षिकस्तदा। व्यासात्मको ज्ञानमहाब्धिचन्द्रमाः कथावसाने निजलाभपूर्णः। प्रेम्णा पठन् भागवतं शनैः शनैः दृष्ट्वा तस्या परमोर्तेजसं सद्यं समुत्थाय तदुर्महासनं प्रीत्यासुरर्षिस्तमपूजयत् सुखं चतो वदत्संशृणुतामलाङ्गिरम्। श्रीशुक उवाच निगमकल्पतरोर्गलितं फलम् सुखमुखादमृतद्रवसंयुतं पिबत भागवतं रसमालयम्। मुहुरहो रसिका भुवि भावुकाः धर्मः प्रोक्षित कैतवोऽत्र परमो। श्रीमत्सराणां सतां वेद्यमवास्तवमत्र वस्तुंशिवदं तापत्रयोन्मूलनं। श्रीमद्भागवते महामुनिकृते किं वा परैरीश्वरः सद्यो हृदवरुध्यते त्रिकृतिभिः शुश्रूभिस्तत्क्षणात्। श्रीमद्भागवतं पुराणतिलकं यद् वैष्णवानां धनं यस्मिन् पारमहंस्यमेव मूलं ज्ञानं परं गीयते। यत्र ज्ञानविरागभक्तिसहितं नैष्कर्म्यमाविष्कृतं तच्छृण्वन् प्रपठन् विचारणपरो। भक्त्या विमुच्येन्नरः स्वर्गे सत्ये च कैलासे वैकुण्ठे नास्यमं रसः। अतः पिबन्तु सद्भाग्या मामुञ्चित्कर्हिचित्। सूत उवाच एवं ब्रुवाण इतबादरायणौ मध्ये सभायां हरिराविरासीत्। प्रह्लादबद्धुद्धव फाल्गुनादिभिः वृतसुरस्यस्तमपूजयश्च तान्। दृष्ट्वा प्रसन्नं महदासने हरिं ते चक्रे कीर्तनमकृतस्तदा। भवो भवान्या कमलासनस्तु तत्रागमत्कीर्तनदर्शनाय। प्रह्लादस्तालधारी तरलकथितया चोद्धव कांस्यधारी। वीणाधारी सुरर्षि स्वरकुशलतया रागकर्तार्चनोऽभूत्। इन्द्रो वादितमृदङ्गं जय जय शूकरा कीर्तने ते कुमारा। यत्राग्रे भाववक्ता सरसरचनया व्यासपुत्रो बभूव। अनर्थमध्ये त्रिकमेव तत्र भक्त्यादिकानां नटवत्स्वतेजसाम्। अलौकिकं कीर्तनमेतदीक्ष हरिप्रसन्नोऽपि वचो ब्रवीत्तत। मत्तो वरं भावव्रताद्मूढध्वं प्रीतः कथा कीर्तनतोऽस्मि साम्प्रतं। श्रुत्वेदि तद्वाक्यमतिप्रसन्नाः प्रेमाणचित्ता हरिमुचिरेते। नगाः गाथा शुचिसर्वभक्तैरेभिस्त्वया भाव्यमिति प्रयत्नात् मनोरथोऽयं परिपूर्णीय। तथेति चोक्त्वान्तरधीयताच्युतः ततो नमन्तश्चरणेषु नारद। तदा सुखादीनपि चापताशांश्च। अथो प्रहिष्टा परिनष्टमोहा सर्वे योऽपीतकथामृतास्ते। भक्तिसुताभ्यां सह रक्षितासा शास्त्रे स्वकीयेऽपि तदा सुखेन। अथो हरिर्भागवतस्य सेवना चित्तं समायाति वैष्णवानां। दारिद्र्यदुःखज्वरदाहितानां मायापिशाचे परिमर्दितानां संसारसिन्धौ परिपातितानां क्षेमाय वै भागवतं प्रगर्जति। शौनक उवाच सुखेन उक्तं कदा राज्ञे गोकर्णेन कदा पुनः सुरसै कदा ब्राह्मै छिन्दे मे संशयन्त्विमं। सूत उवाच आकृष्टनिर्गमास्त्रिंशत् वर्षाधिकते गते कलौ नवमितो नभस्ये च कथारम्भं शुको करेत् परीक्षश्रवणान्ते च कलौ वर्षत्सतत्वयि
शुद्धे शुचौ नौम्यां च धेनुजो कथयत् कथां तस्मादपि कलौ प्राप्ते 30 वर्षगते सति ऊचुरुजे सिते पक्षे नौम्यां ब्रह्मणस्वताः इत्येतत्ते समाख्यातं यत्पृष्टोऽहं त्वया नघ कलौ भागवती वार्ता भवरोगविनाशिनी कृष्णप्रियं सकलकल्मषनाशनं च मुक्तिहेतुमिह भक्तिविलासकारी सन्तकथानकमिदं पिबतादरेण लोके हि तीर्थपरिशीलनसेवया किं स्वपुरुषमपि विवेक्ष्य पाशहस्तं वदति यमः किल तस्य कर्णमूले परिहर भगवत्कथासमत्तान् प्रभुरहमन्नृणां न वैष्णवानाम् असारे संसारे विषयविषसङ्गाकुलधियः क्षणार्धं क्षेमार्थं पिबत शुकगाथातुलसुधां किमर्थं व्यर्थं वो व्रजतकुपते कुत्सितकथे परीक्षितसाक्षी यत् श्रवणगतमुन्मुक्त्यक्तिकथने रसप्रवाहसंस्थेन शेषुके नेरिता कथा कंठे संबध्यते येन स वैकुण्ठप्रभुर्भवेत् इति च परमगुह्यं सर्वसिद्धान्तसिद्धं सबत निगदितं ते शास्त्रपुञ्जं विलोक्य जगत्सुखकथा तो निर्बलं नास्ति किञ्चित् पिब परमसुखहेतुर्द्वादशस्कन्धसारम् एतां नो नियततया शृणोति भक्त्या यश्चैन्यां कथयत् शुद्धवैष्णवाग्रे तौ सम्यक् विधिकरणात् फलं लभेते याथार्थ्यान्न हि भुवने किमप्यसाध्यम्। हरिः ओम्। श्री पद्मपुराणे उत्तरखण्डे श्रीमद्भागवत महात्म्ये श्रवणविधिकथनं नाम षष्ठोत्सवः। श्रीमद्भागवत महात्म्यं सम्पूर्णं। हरि ओं तत्सत्। यदक्षरपदभ्रष्टं मात्राहीनं च यद्भवेत् तत्सर्वं क्षम्यतां देव प्रसीद परमेश्वर। अज्ञानाद्विस्मृते भ्रान्त्या यन्नूनम् अधिकं कृतं तेन सर्वेण सर्वात्मा प्रसन्नो भव सर्वदा। हरिः ओं। श्रीकृष्णार्पणमस्तु।